श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। जायसी चेत् कर्मणस्ते। जायसी चेत् कर्मणस्ते। मता बुद्धिर्जनार्दन। मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे मान्। तत्किं कर्मणि घोरे माम् नियोजयसि केशव। नियोजयसि केशव। व्यामिश्रेणेव वाक्येन। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य। तदेकं वद निश्चित्य। येन श्रेयोऽहमाप्नुयाम्। येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच। श्रीभगवानुवाच। लोकेऽस्मिन् विविधा निष्ठा। लोकेऽस्मिन् विविधा निष्ठा। पुरा प्रोक्ता मया नघ। पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानाम्। ज्ञानयोगेन साङ्ख्यानाम्। कर्मयोगेन योगिनाम्। कर्मयोगेन योगिनाम्। न कर्मणामनारम्भा। न कर्मणामनारम्भा। नैष्कर्म्यं पुरुषोऽश्नुते। नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यसनादेव। न च सन्न्यसनादेव सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म। कार्यते ह्यवशः कर्म। सर्वः प्रकृतिजैर्गुणैः। सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्। य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा। इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन। नियम्यारभतेऽर्जुन। कर्मेन्द्रियैः कर्मयोगम्। कर्मेन्द्रियैः कर्मयोगम्। असक्तः स विशिष्यते। असक्तः स विशिष्यते। नियतं कुरु कर्मत्वम्। नियतं कुरु कर्मत्वम्। कर्मज्यायो ह्यकर्मणः। कर्मज्यायो ह्यकर्मणः। शरीरयात्रापि च ते। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। मुक्तसङ्गः समाचर। सह यज्ञः प्रजाः सृष्ट्वा। सह यज्ञः प्रजा सृष्ट्वा। पुरोवाच प्रजापतिः। पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वम्। अनेन प्रसविष्यध्वम्। एष वोस्त्विष्टकामधुक्। एष वो स्विष्टकामधुक्। देवान् भावयतानेन। देवान् भावयतानेन ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। परस्परं भावयन्तः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। दास्यन्ते यज्ञभाविताः। तैर्दत्तान् प्रदायेभ्यो। तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः। यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा। भुञ्जते ते त्वघं पापा। ये पचन्त्यात्मकारणात्। ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि। अन्नाद् भवन्ति भूतानि। पर्जन्यादन्न सम्भवः।
पर्जन्यादन्नसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः नानुवर्तयति हयः अघायुरिन्द्रियारामो अघायुरिन्द्रियारामो मोघं पार्थ स जीवति मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नैव तस्य कृतेनार्थो नाकृते नेह कश्चन नाकृते नेह कश्चन न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं तस्मादसक्तः सततं कार्यं कर्म समाचर कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः आस्थिता जनकादयः लोकसङ्ग्रहमेवापि लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः तत्तद्देवेतरो जनः तत्तद्देवेतरो जनः स यत्प्रमाणं कुरुते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यम् न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि वर्त एव च कर्मणि यदि ह्ययं न वर्तेयम् यदि ह्ययं न वर्तेयम् जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्त्रितः मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् न कुर्यां कर्म चेदहम् शङ्करस्य च कर्ता स्याम् शङ्करस्य च कर्ता स्याम् उपहन्यामिमः प्रजाः उपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसो सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् श्रीकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा अहङ्कारविमूढात्मा कर्ताहमिति मन्यते कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणकर्मविभागयोः गुणागुणेषु वर्तन्त गुणागुणेषु वर्तन्त इति मत्वा न सज्जते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् तान् कृष्णविदो मन्दान् कृत्स्नविन्न विचालयेत् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा
सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः युद्धस्व विगतज्वरः ये मे मतमिदं नित्यम् ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्य सदृशं चेष्टते स्वस्य प्रकृतेर्ज्ञानवानपि प्रकृतेर्ज्ञानवानभि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः परधर्मो भयावहः अर्जुन उवाच अर्जुन उवाच अथ केन प्रयुक्तोऽयम् अथ केन प्रयुक्तोऽयं पापञ्चरति पूरुषः पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः बलादिव नियोजितः श्रीभगवानुवाच श्रीभगवानुवाच काम एष क्रोध एष काम एष क्रोध एष रजोगुणसमुद्भवः रजोगुणसमुद्भवः महाशनो महापाप्मा महाशनो महापाप्मा विद्येनमिह वैरिणम् विद्येहमिह वैरिणम् विद्येनमिह विद्येनमिह वैरिणम् वैरिणम् धूमेनाव्रियते वह्निर् धूमेनाव्रियते वह्निर् यथादर्शो मलेन च यथादर्शो मलेन च यथोल्बेनावृतो गर्भस् यथोल्बेनावृतो गर्भस् तथा तेनेदमावृतम् तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय कामरूपेण कौन्तेय दुष्पूरेणानलेन च दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धि इन्द्रियाणि मनोबुद्धि रस्याधिष्ठानमुच्यते रष्टाधिष्ठानमुच्यते एतैर्विमोहयत्येष एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ नियम्य भरतर्षभ पाप्मानं प्रजह्येनं पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो जहि शत्रुं महाबाहो कामरूपं दुरासदम् कामरूपं दुरासदम् ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम कर्मयोगो नाम तृतीयोऽध्यायः तृतीयोऽध्यायः